ओम। मंगलादीनि मंगलमध्यानि मंगलान्तानि च शास्त्राणि प्रथन्ते वीरपुरुषाणि भवन्त्यायुष्मत्पुरुषाणि साध्ये तारस्य वृद्धियुक्ता सिद्धार्थ यथार्थो इति भास्वत्या पूर्वं वयं मंगलम् आचरामः। ओम पर्यंकाग्रंथिबंध त्रिगुणितभुजगा श्लेष संवीत जानो रन्तः प्राणावरोध विपरत सकल ज्ञान रुद्धेन्द्रियस्य वाह। आत्मन्यात्मानमेव व्यपगतकरणं पश्यतस्तत्त्वदृष्ट्या शम्भुर्वः पातु शून्ये क्षणघटितलया ब्रह्मलग्ना समाधि शम्भुर्वः पातु शून्ये क्षणघटितलया ब्रह्मलग्ना समाधि। नमो नमः सर्वेभ्यः। अद्यतनः कार्यक्रमः वर्तते वैदिकगणेन समायोजितः। अयं समवायः कवीनां समवायः वर्तते। तथा च वयं सर्वे जानीमः यत् कियन् महत्त्वम् आदत्ते अयं श्रावणमासः। तथा च श्रावण्यः पौर्णमास्यः कीदृशी महत्ता कियान् च गरिमा इति सर्वं वयं जानीमः। तथा च विप्राणाम् इदं संगमदिष्टत्वम् एति। इदं दिनं संगमदिष्टत्वम् एति नात्यन्तम् अविदितं वर्तते विदुषां यत् संस्कृत संस्कारयोः उभयोरपि अयम् आश्रयः अयं संगमकरो अनेहा वर्तते। यतोहि संस्कारः कीदृक् एवं च संस्कृतं कीदृक् वर्तते इति अनेकं वचो विचार गर्भनिगूहितं वर्तते। तथा च संस्कृताय किमपि देयम् इति मत्या वैदिकगणोऽयं प्रचलत्यहर्निशम्। वयं च संस्कृतज्ञाः संस्कृताय निस्वार्थं किं कुत्र कुर्मः इति विचार्यम् अस्माभिः। नाधिकं किमपि अहं ब्रवीमि कथनीयं तथा नास्ति मम। तथापि काव्यकलापक्रिययापि तथा च शास्त्रार्थ विचारेणाथ धन्यान् कुर्महे वयम्। एवं च इदं दिनं संस्कृतदिनं समुपलक्ष्य अयं समारम्भः वैदिकगणेन समायोजितः वर्तते। अत्रत्यं प्रामुख्यं वदन्तः सन्ति सखायः वत्सराजशर्माणः सन्ति। अपि च कार्यक्रमस्यास्य अध्यक्षत्वम् आवोढुम् अहम् अनुरुन्धे वैदिकगणस्य समालोचकान् एवं च विवेचकान् तथा च श्लोकशल्यविभागाध्यक्षतां समवलम्बमानान् श्री विष्णुकांत शुक्ल गुरुवरान्। एवं च तेषां विषये मया तेषां जन्मदिनेपि किञ्चित् उक्तम् आसीत्। तेषु श्लोकेषु मध्ये एकः श्लोकः मया श्राव्यते। विद्यया सुरगुरुन् गुरुविष्णु कांत शुक्ल महनीय यशस्कान् श्लोक शल्य चिकित्सक भागान् श्लोक शल्य विचिकित्सक भागा ध्यक्षता पदमलङ्क्रियते ये संस्कृतस्य कृतिभिर्विविधाभिः कास्यते कविकलादिकलाप शुक्लकीर्तिकृत शुक्लगुणानु गम्य कांति सहितान् बुधकान्तान् इत्यादि। एवं च अत्र समवेताः सन्ति। अत्र विदुषः कवयः विदुषः कवीन् प्रति अहं क्रमेण अत्र आह्वयामि। ते च के सन्ति इति तत्र निवेदितमासीत्। यतोहि पूर्वम् अत्र श्री सहदेव जोशी महाभागाः सन्ति। ये वैदिकगण गुजरातस्य अध्यक्षभूताः सन्ति। एवं च द्वितीय कवित्वेन अत्र सन्ति श्री कुशाग्रनिकेताः। तथा च ते वैदिकगणतः अध्यक्षाः सन्ति अमेरिकातः। एवं च अपरस्य नाम अत्र प्राप्तं तथा च आराध्य गौरवस्य इति। स च महाराष्ट्रस्य वैदिकगणाध्यक्षः। तेषामपि अहं स्वागतं व्याहरामि स्वशब्दैः। तथा च अत्र सन्ति डॉक्टर सुबोध कुमार मिश्र भागवती महावर्याः। ये अध्यक्षतां निर्वहन्ति वैदिकगणस्य असम प्रदेशस्य। एवं अनुक्रमेण एते विद्वांसः एवं च कवयः सन्ति इति मन्ये।
तथा च पूर्वम् अत्र यथा नाम प्राप्तं, यथा आख्या प्राप्ता, तथैव अहम् अनुरुन्धे सहदेव महोदयं। तथा च एकः श्लोकः अस्ति, मया उच्यते, सहदेवोऽप्यलुप्योऽयं नारुक्ष्यं वचनं यथा, सहदेवोऽप्यलुक्ष्योऽयं नरुक्ष्यं वचनं यतः, यस्य तस्मात् चिक्कणात्मं व्युत्पत्तेरुपनाम तत्। कथम् इति तत् व्याहृतं मया। अस्तु। सर्वेभ्यः सादरं प्रणामः। एकैश्वर्ये स्थितोऽपि प्रणतबहुफले यस्वयं कृत्तिवासा, कान्ता सम्मिश्रदेहोऽप्यविषयमनसां यः पुरस्ताद्यतीनाम्, अष्टाभिर्यस्य कृत्स्नं जगदपि तनुभिर्बिभ्रतो नाभिमानः, सन्मार्गालोकनाय व्यपनयतु सवस्तामसीं वृत्तिमीशः। साधु साधु। सूक्ष्माय शुचये तस्मै नमो वाक्तत्वतन्तवे, विचित्रो यस्य विन्यासो विदधाति जगत्पटिं, विचित्रो यस्य विन्यासो विदधाति जगत्पटिं। सादरं सर्वानपि प्रणतोऽस्मि। प्रथमं तु अस्य काव्यसत्रस्य अध्यक्षाः सन्ति, के तान् न विदन्ति। एभिः पूर्वमेव उक्तं मम नादः श्रूयते इति। येषां नादः विना ध्वनियन्त्रमपि श्रोतुं वयं प्रभवामः, तादृशः विलक्षणः नादः येषां, ते पूज्याः उदितोदिताः निर्मितिनिर्माणमार्मिकाः श्री विष्णुकान्त शुक्लजी गुरुवर्याः, तान् सादरं प्रणतोऽस्मि। पुनः अतिशयेन अहं स्मरामि पूज्यानां, तत्र भवतां पुरस्कृत पद्मश्री पुरस्काराणां श्री रमाकान्त शुक्लजी महाभागानां सारस्वतीं चेतनां सादरमहं नन्नमिमि, तामपि चेतनां। तेषां वारं वारं स्मरणं जायते, तेषां च नादः वारं वारं हृदि जायते। ते पूर्वम् आगच्छन्ति स्म, पुनः अस्मान् बोधयन्ति स्म इत्यपि अहं सादरं सकार्तज्ञं स्मरामि। एतस्य वैदिकगणस्य संरक्षकाः सञ्चालकाः वत्सदेशराजशर्ममहाभागाः, तानप्यहं प्रणतोऽस्मि, तेषामपि अहम् अभिनन्दनं करोमि। एतस्य सत्रस्य सञ्चालकः अत्र अहं द्रष्टुं शक्नोमि यद् वयं तु कस्यचन नाम राज्यस्य सञ्चालकः, यथा अहं गुर्जरप्रदेशस्य इति लिखितमस्ति, आराध्यजी महाभागः महाराष्ट्रस्य, एते तु नेपाल देशस्य, सम्पूर्णस्य देशस्य सञ्चालकाः अध्यक्षाः सन्ति, तानपि अहं प्रणतोऽस्मि। इदानीं कवितां प्रस्तौमि। प्रथमं वागर्थपरम्पराम् अधिकृत्य कानिचन पद्यानि अत्र प्रस्तौमि। उत्पन्ना भुवि बभूव भगवद् वाल्मीकिवक्त्रात् पुरा, यस्याः पालनपोषणे च भगवान् व्यासश्चकार स्वयं, यावव्रे विदुषां वरं कविवरं श्रीकालिदासं वरं, सा वागर्थपरम्परा विजयते काव्यस्य भव्यस्य नः। या भासस्य विभासितार्थविभवा काप्यद्भुता शैलुषी, या बाणस्य तिरस्कृतामृतझरी कादम्बरी काव्यभूत्, या भूतिर्भवभूतिभावभवने दिव्यं मुरारेस्तपः, सा वागर्थपरम्परा विजयते काव्यस्य भव्यस्य नः। या शास्त्रं कमलोद्भवोद्भवमुने सौभाग्यसीमस्थितं, या भाभूदथ भामहस्य भणिते लङ्कारजङ्कारिते, या ज्ञानाध्वनिवामनस्य मधुरा रीतिप्रतीतिर्नवा, सा वागर्थपरम्परा विजयते काव्यस्य भव्यस्य नः। या दर्शार्पितसुन्दरार्थविभवा काव्याकृतिर्दण्डिनो, यालङ्कारसरस्वती तस्योद्भटस्योद्भटा, या ध्वन्यध्वनिभिर्ध्वनिर्ध्वनिकृतो धीमद्भिराधारितः, सा वागर्थपरम्परा विजयते काव्यस्य भव्यस्य नः। या सेव्याप्यथ कुन्तकस्य सुधियो वक्रोक्तिवीथिर्नवा, याप्यौचित्यविचारचारुचरिता क्षेमेन्द्रदिव्यप्रभा, या भट्टस्य च मम्मटस्य महिता
मेधाति मेधाविनः सा वागर्थपरम्परा विजयते काव्यस्य भव्यस्य नः या भास इति वागर्थपरम्परामधिकृत्य कानिचन पद्यानि। इदानीं जगदाधारीकृत्य जगत् कीदृशम् अस्ति तर्हि अहम् एतत् जगन्नाट्यमिव पश्यामि। यथा जगन्नाट्यं प्रवक्ष्यामि लघ्व्या कवितया महत् उदितोदित विज्ञातम् उदितं मानसालये। अस्य नाटकस्य कः निर्माता चेत् भगवान् अस्य निर्माता सनिर्देशकरो वरो तेनेदं रचितं नाट्यं जगदाख्यं महाद्भुतं तेनैव आविष्कृता भूमि रंगभूमिरिवार्थतः इयत्ते वाद्भुतत्वस्य जननीव चमत्कृतेः सा भूषिता च तरुभिर्नदीभिर्गिरिभिर्वनैः विविधैः पक्षिभिश्चित्रैर्जन्तुभिर्जीविभिश्चरैः वयं पात्रीकृता नाट्ये कुशला हि कुशीलवाः ये नात्मानं विजानन्ति साधारणकृतिं गताः ये आत्मानं न विजानन्ति मिथ्याभूतेषु पात्रेषु तथास्माभिः कृतः श्रमः विस्मृतिस्त्वात्मनः सत्ये चिरायाविरभूद्यथा एको हिन्दुः परः ख्रिस्तः यवनोऽन्यः परे परे यत्र नो मानवो भावस्तत्रात्मत्वस्य का कथा यत्र नो मानवो भावः तत्र आत्मत्वस्य का कथा यथार्थं यत् सुखं तत्तु दुःखत्वेनावलोकितं दुःखं यच्च यथार्थं तत् सुखत्वेन मतौ अज्ञानं ज्ञानरूपेण स्वीकृतं क्षणतोषकृत् अक्षुण्णं विमलं नित्यं ज्ञानमन्तर्हितं क्वचित् कृत्ये कृत्य धियो येते अकृत्ये कृत्यबुद्धयः कान्दिशीका भयक्रान्तः प्रसुप्ता मूढतां गताः नता हि विस्मृतात्मानस्तथाहं भावभूषिताः यथा प्रहसने हास्यं कारयन्तो विटादयः न ज्ञानं नाटकारम्भे अस्माकं पात्राणां न ज्ञानं नाटकारम्भे नवान्ते च प्रवर्तते नाट्यं नाट्यं पुनर्नाट्यं बहुनामत्र जायते जन्मानि जन्मान्तराणि भवन्ति अस्माभिर्मूढमतिभिः परमात्मा नटीकृतः परमात्मा नटीकृतः सर्वत्र स्थापितः अत्र तत्र सर्वत्र स्थापितो नान्तः सकृदप्यवलोकितः अन्तः सकृदपि नावलोकितः मार्गयन्ति मृगाः एते अन्तरस्थितां कस्तूरीमन्यत्र मृगाः मार्गयन्ति इतस्ततो हि पशवो भ्रमन्ति भ्रान्तचेतसः परमेषः प्रपञ्चस्तु चिरं नाट्यस्य जीवितं परम एषः प्रपञ्चस्तु चिरं नाट्यस्य जीवितं सत्ये महति विज्ञाते क्व नाट्यं क्व च नाट्यकृत् यदानीं जगन्नाट्यस्य सत्यं विज्ञातं भवति तदानीं नाट्यस्यापि लोपः भवति नाट्यकृतः अपि लोपो भवति यथा ब्रह्मभावना आविर्भवति अयम् आत्मा ब्रह्म इत्यादि तो सत्ये महति विज्ञाते क्व नाट्यं क्व च नाट्यकृत् इदं प्रकटितं नाट्यं मदीय हृदयालये स्तुत्यस्य नौचिन्ता प्रस्तुतं भवतां पुरः इत्येव उक्त्वा अन्यानपि वयं कविजनां शृणुमः इति कृत्वा विरमामः पुनः सादरं सर्वान् प्रणतोऽस्मि। धन्यवादः। एते आचार्याः सन्ति ये हृदयङ्गमेन कवित्वेन अस्मान् कृतार्थयन्ति। एवमेव अहं यथाक्रमं तथैव आराध्य गौरव महोदय ये सन्ति महाराष्ट्रस्य वैदिकगणाध्यक्षाः भूताः तान् आह्वयामि। सादरं प्रणमामि सर्वेभ्यः। रवः श्रूयते वा? एवं श्रूयते। सादरं प्रणमामि सर्वेभ्यः। अभिरूपभूयिष्ठायाम् अस्यां सभायां श्री पंडित विष्णुकान्त शुक्ल महाभागानाम् अध्यक्षतायां अत्र किमपि यथामति यल्लिखितं तत् स्तौमि।
तत्सर्वेषां विदुषां तोषाय मोदाय च भवेत् इति प्रार्थये इति इच्छया एव तत्र प्रस्थौमि। मम विषयस्तु सर्वे युवकानाम् अतीव प्रियविषयः यथामति लिखितः शृङ्गाररसः एव। तत्र प्रथमं काव्यम् इदं सादरं सर्वेभ्यः गुरुभ्यः प्रणम्य नतिततिरातन्य सर्वान् मम काव्यपाठं प्रारभे। प्रथमं तत्र इन्द्रवज्रा वृत्ते पृष्टोऽहमेवं प्रियया सुकाव्यैः हृष्टां पुरा प्रेष्यसि नाधुना माम्। पञ्चे स्थितिं मे नु कथं विधेताम् शुष्कं कवित्वं विरहातपेहा। एकः कश्चिदयं कविः तस्य प्रियया पृष्टः यत् हे प्रेमिन् मां पुरा त्वं सुकाव्यैः रुष्टां प्रेष्यसि, इदानीं न प्रेष्यसि, किम् अभवत्, किं जातं? तर्हि अयं कविः वदति विधिमुपलक्ष्य, हे विदे तां प्रियतमां कथं मम हृदयस्य पीडां, कथं मम हृदयस्य स्थितिम् अहं पञ्चे अहं स्पष्टीकुर्यां यत् तस्याः विरहस्य आतपे तस्य कवेः कवित्वमपि शुष्कं जातम्। अतः किमपि न स्फुरति मनसि, तर्हि कथं त्वाम् इदानीम् अहं सुकाव्यैः प्रेष्यामि इति महती शङ्का वर्तते इति अयं कवेः भावः अत्र अस्मिन् काव्ये प्रस्तुतः। अपरं च काव्यम् एकां परिस्थितिम् उपलक्ष्य काच सा परिस्थितिः इति काव्येन एव स्पष्टी भविष्यति। मन्दाक्रान्तावृत्तमनुसृत्य ओष्ठौ कामी नयनयुगलं श्लाघयित्वा वदद्यत् नासावक्रा हरति हृदयं हे प्रिये मे परन्ते। क्रोधाग्निः हृत् व्यथयति भृशं नासिकाग्रे स्थितस्तं श्रुत्वैतत्सा झटिति कुपिता ताडयत्वक्रदृष्ट्या। नाम कश्चित् कामी तस्य प्रियायाः ओष्ठौ नयनयुगलं च श्लाघयित्वा अवदत् यत् हे प्रिये तव वक्रासिका मम हृदयं हरति, परन्तु तव नासिकाग्रे स्थितः सः क्रोधाग्निः मद हृदयं व्यथयति, भृशं व्यथयति। एतत् श्रुत्वा झटिति सा प्रियतमा वक्रदृष्ट्या तं कामिनम् अताडयत् इति तत्र भावः। अनन्तरं पुनः नाम दृश्यते समाजे यदृश्यते सर्वत्र, नाम प्रामुख्यतः महाविद्यालये ये छात्राः सन्ति वा कुत्रचिदपि ये कामिनः सन्ति वा तेषां भावमनुसृत्य इदं लिखितं पुनः मन्दाक्रान्तवृत्ते एव। प्रेमी कुर्यात् कमपि हि नवाल्पं प्रमादं कदा सन् भ्रान्तो भ्रान्तः परुषवचनैः ताड्यते निश्चितं भो। गेहान्तर्बहिरपि परं कामिभिः कामिनीनां युक्ता युक्ता निखिलकृतयो पालनीयाः कथञ्चित्। अत्र अस्मिन् पद्ये भावः कल्प्यते यत् यः प्रेमी अस्ति सः भ्रान्तः सन् अभ्रान्तः सन् वा कदाचिदपि पादं करोति वा तर्हि अपि तथापि परुषवचनैः तस्य ताडनं निश्चितमेव तस्य प्रियतमया। परन्तु गेहादन्तरपि, गेहादन्तः भवतु वा बहिर्भवतु वा कुत्रापि कामिनीनां तु युक्ताः अयुक्ताः च निखिलकृतयः सर्वाः कृतयः कामिभिः पालनीयाः एव सन्ति। तत्र परुषवचनैः कामिजनाः कामिनीं ताडयितुं न शक्नुवन्ति इति तत्र भावः। परन्तु भ्रान्तः सन् अभ्रान्तः सन् वा यदि तैः किमपि प्रमादं क्रियते तर्हि तत्र तेषां तु ताडनं निश्चितमेव शब्दसुबनैः एव। विनोदकण्ठितो अयं जनः कामदेवं वदति। पुनः एतत् शिखरिणी वृत्ते
प्रियायाः केशेषु व्यलदधुना पुण्ड्रकलते क्षणे विद्यन्ति मे रिपुमिव भटश्चापकुशलः प्रिया प्रेम्ण्यन्धं मां व्यथयति च कृत्वा मदसा त्वमेवैतत् कष्टं जनयसि सखे पंचशररे। हे पंचशर, प्रियायाः केशेषु या पुण्ड्रकलता व्यलसत् आसीत्, पुरा व्यलसत् सा पुण्ड्रकलता, सा अधुना मम नेत्रे विद्यन्ति। कथं विद्यन्ति चेत् रिपुमिव भटश्चापकुशलः, यथा चापकुशलः भटः रिपुं विद्यति तथैव इयं पुण्ड्रकलता इदानीं मे नेत्रे विद्यन्ति। मां प्रिया प्रेम्णि अंधं कृत्वा व्यथयति। हे मदन, अहं जानामि, हे पंचशर, अहं जानामि, त्वमेव एतत् कष्टं जनयसि। यतो हि सा पुण्ड्रकलता तु तेन आदौ सर्वथा तस्य प्रियायाः केशेषु एव दृष्टा। इदानीं सः पुण्ड्रकलतां पश्यति यत्र कुत्रापि, परन्तु ते स्मर्यते यत् तस्य प्रियतमा तस्य तेन साकं नास्ति इति। अतः सा पुण्ड्रकलता अपि कंटकमिव वा रिपुमिव भटश्चापकुशलः इति यदुक्तं, यत् चापकुशलः इव भटः रिपुमिव तं तस्य नेत्रे विद्यति। अपरं च कस्यचित् कामिनः स्वप्नभङ्गे सः स्वप्नं पश्यति स्म, परन्तु सहसैव तस्य निद्राभङ्गः जातः, स्वप्नभङ्गः जातः। तर्हि तदनुसृत्य सः पुनः वदति विधिं प्रति, पादौ पङ्कमयौ सरोवरतटे तत्राङ्घ्रिपङ्क्तिः कृता चाञ्चल्याज्जनितश्च नूपुररवो हृद्यः प्रियायाः श्रुतः श्रान्तौष्टकरौ मज्जचरणौ शीते जले संस्थितौ दृष्ट्वा वां सुखिनौ त्वयैव विहितो नौ विप्रयोगो विधे। अतः विधिमति यत् हे विधे, आवां सुखिनौ दृष्ट्वा त्वया एव आवयोः विप्रयोगः विहितः। आवां दृष्ट्वा यथा पादौ आवयोः पादौ पङ्कमयौ सरोवरतटे तत्र च अस्माभिः अङ्घ्रिपङ्क्तिः कृता, नाम पदचिह्नानि स्थापितानि। चाञ्चल्याज्जनितश्च नूपुररवो हृद्यः प्रियायाः श्रुतः, तत्र प्रियायाः चाञ्चल्याज्जनितः नूपुररवः अपि श्रुतः। श्रान्तौ आवां श्लिष्टकरौ चरणौ शीते जले निमज्य संस्थितौ त्वं त्वया न अस्माकं सुखं दृश्यते, एवं त्वम् अस्माकं सुखं द्रष्टुं न शक्ष्यामि। अतः आवां सुखिनौ दृष्ट्वा त्वया एव आवयोः विप्रयोगो विहितः इति तत्र भावः। इति तत्र सः नाम विधिं वदति क्रोधितो भूत्वा, क्रुद्धो भूत्वा। अनन्तरम् इदानीं सः एव विरहोत्कण्ठितः जनः मेघं वदति, मेघं मित्रं प्रकल्प्य वदति, कान्तावियोगसमये शशिदर्शनङ्खे ज्ञात्वेति तद्भवति मे बहुतापदं रे। त्वङ्गूहसे बहुविधैः कठिनैः प्रयत्नैश्चन्द्रं सखे मम कृते वद मेघ सत्यं। हे सखे, हे मेघ, सत्यं वद। कान्तावियोग समये आकाशे शशिदर्शनं, चन्द्रस्य दर्शनं मत्कृते बहु आपदं वर्तते इति ज्ञात्वा एव त्वं बहुविधैः कठिनैः प्रयत्नैः तं चन्द्रं मत्कृते एव गूहसे। अतः त्वं सत्यं वद यदेषा एव स्थितिः अस्ति। मत्कृते त्वं यत्नान् करिष्यसि इति। मेघं नाम मित्रं प्रकल्प्य। इदानीं वयं सर्वे तु जानीमः यत् पंचशरस्य पंचबाणस्य मदनस्य च पंचबाणाः सन्ति। ते बाणाः च वयं जानीमः एव, परन्तु केनचित् कविना पुनः के बाणाः पंचबाणाः मदनस्य इति विचिन्त्य अत्र लिखितम् एतत् काव्यं।
मंदाक्रांतावृत्तम् अधिकृत्य वेणी कृष्णा विविधभरणैः पुण्ड्रकेनापि सज्जा क्रीडारक्तं च वदनमहो पक्ष्मलाक्ष्याः कटाक्षः मन्दं हास्यं रुचिरलपितं पञ्चबाणस्य बाणा एते ते यैः कुशलकुशलाः अश्रमेणाभिभूताः। अत्र पञ्चबाणाः कल्प्यन्ते। या वेणी कृष्णा विविधभरणैः पुण्ड्रकेनापि सज्जा, या कृष्णा वेणी विविधभरणैः पुण्ड्रकेण अपि सज्जा वर्तते। व्रीडा रक्तं च वदनमहो, तस्या व्रीडया रक्तं वदनं, तथा च पक्ष्मलाक्ष्याः कटाक्षः, कटाक्षदृष्टिः अपि तृतीयं बाणं भवितुमर्हति। प्रथमं बाणं वेणी या विविधभरणैः पुण्ड्रकेण च सज्जा वर्तते, द्वितीयं बाणं व्रीडारक्तं वदनं, तृतीयं बाणं पक्ष्मलाक्ष्याः कटाक्षः, चतुर्थो बाणः क्षम्यतां मन्दं हास्यं रुचिरलपितं। मन्दं हास्यमिति चतुर्थो बाणः, तदनन्तरं रुचिरलपितं मधुरं लपितं मधुरसम्भाषणम् इति पंचमो बाणः अत्र कल्पितः। एते पञ्चबाणस्य बाणाः सन्ति यैः कुशलकुशलाः, यैः कुशलेऽपि कुशलाः जनाः अश्रमेण एव अभिभूताः भवन्ति, अश्रमेण एव पराभूताः भवन्ति कामिनीनां समक्षम् इति विचिन्त्य कृतमेतत् लिखितमेतत् काव्यं यथामतिः इत्युक्त्वा विरमामि विस्तरात्। मन्ये सर्वेषां मोदाय तोषाय च अभूत् अयं काव्यपाठः। धन्यवादाः। धन्यवादः भवद्भ्यः। आराध्य गौरवो नाम कवित्वेनालङ्कृतो महान्, कवित्वेनालङ्कृतो महान्, शृङ्गारेणाभिधत्ते स्म सौहार्द्यं सुहृदो महत्, सौहार्द्यं सुहृदो महत्। एतैः आचार्यवर्यैः अत्र शृङ्गारेण तत्र बहुविधाः पक्षाः निरूपिताः। एवञ्च इतः परम् अहं यतोहि उच्यते महावैयाकरणैः भट्टिसदृशैः उच्यते न तज्जलं यन्न सुचारु पंकजं तद यद अलीन षट्पदं न षट्पदोचे न दुर्यः कलम न गुंजितं तन्न जहारयन् मनः। तद गुंजितं नास्ति, तद गुंजितत्वं तत्र नास्ति यत्र मनः न हरति इत्याकारकं भावं तत्र महावैयाकरणः भट्टी प्रस्तौति। एवमेव अत्र मनः आवर्जितं भवति, तस्मात् इदं गुञ्जितमेव इति निश्चीयते। तथैव अहं यथाक्रमम् इतः परम् आह्वयामि डॉक्टर सुबोध कुमार मिश्र महाभागान्, ये अध्यक्षभूताः सन्ति वैदिकगणस्य असमप्रदेशात्। नमामि। सार्धमेयः गुरुवर्यः विष्णुकण्ठशुक्लमहाभागः, उपस्थितः संस्कृतसेवकः, कविसभायाः गीतम् अवश्यमेव निवेदयामि अधुना। मधुरं मधुरं गगनं मधुरं कविकुलभीषणं मधुरं मधुरं भाषा मधुरा श्लोकः मधुरः छन्दः प्रवाहिनी हृदयं मधुरं तोषो मधुरा अमृतं मधुरम् अमृतभाषया सुगतिर्मधुरा मधुरं मधुरं गगनं मधुरं कविकुलभीषणं मधुरं मधुरम्। कामाख्याजननीं नमामि सततं नीलाचले संस्थितां नोटोमापति शम्भुदेववर्तं शिशिर्नमाम्यहं नमाम्यत्र वै।
प्रान्ते संस्कृत सेवकः जनपदे सेवां करोति इच्छया लोकानां सुखबोधनाय ध्वनितं शार्दूल विक्रीडितम् बिन्दा विद्यारंभ दिने पवित्र खचिते शिष्य गुरुर्मेलनम श्राविण्यां हि परंपरानुसरणै ख्यातम दिनं सांप्रतम यासारी गुरुपूजनेन रसिता जहत्युत्तरसारया जहत्युत्तरासारया पुण्या भारत वर्ष काल गणना या संस्कृतेनान्विता पूरे द्वंद्वहन विभूषिते जनपदे या श्रावणी पुण्यदा विश्व संस्कृत सेवका सुशितिथौ स्पृण्वन्ति भक् संस्कृतम् संस्कारान्वित संस्कृतस्य दिवसे संकल्पयुक्तो भवेत् वैना संस्कृतेन संस्कृतमाध्यमेन सततं सर्वं सुसंस्कारेत् पुण्या श्रावण मास चंद्र खसिता छान्द्री प्रशांति प्रदा शैवानंदजितः गुरुः सुवचनै शूरादिकार्यान्वितः ज्ञानान्वेषण युक्त शिष्य सकलः संस्कारितः भाषया वेदाधिष्ठित मंत्र पाठ करने वृद्धि स्मृतिर्जायते सत्यान्वेषण कार्यलग्न जनता जिज्ञासया व्यापिता हुमो पुद्गल चिंतनं जनपदे प्राचीन कालस्मितं तथ्यं विष्णु पुराण वाक्य खचितं यत् पुरा संस्कृतेनान्वितं भाषायाः व्यवहारिकस्य भुवने ज्ञानं विना संभवम् अर्थात ज्ञानं विना असंभवः राष्ट्रं भारतवर्षमद्यापथने ज्ञानान्वितं वर्तते राष्ट्रोन्नयन प्रसंग समये या मान रक्षात्मिका गिर्वक् संस्कृतिकुन्नतिर्विवरणं विषायैर्वर्हते मानं रक्षते भारतस्य सततं गिर्वक् स्वशक्त्यामृतैः वेदे वैदिक संस्कृतं प्रचलितं रामायणे लौकिकं प्राचीनात् समयात् विकासगमितं शुद्धं तथा शोधितं देवानां व्यवहार कर्म खचितेर्क्षेमप्रदं संस्कृतं गिरिवैर्जननी समादरजिता सा संस्कृतिर्धारिणी या भाषा लसितत्र विश्वसदने नानारसे भूषिता भिन्नालंकरणैः सज्जित पदैः नाना गुणैः संस्थिता छन्दोभिर्गतिशील काव्य रसनैः वाल्मीकि व्यासादिः विश्वे संस्कृत मान रक्षण कर्म कुर्वन्ति ते सर्वदा देवानाम् अमृतं कथोपकथनै यत् विस्तृतं सर्वदा रम्य सुंदर वाक्य शुद्धनिजितैः रागादिभिः संस्कृतं धन्या भारतमा यथामृत वसनेर विश्वे सुवैन्दा सदा लोकानां मनसि प्रसारकरणे संस्कारितं संस्कृतं हासेयं मधुरा सदा विलसिता विश्वस्य कोणे गृहे काथिन्न कदापि तिष्ठति न सा क्लेशात्मिका भारती नित्यं संस्कृत भाषया खलु लिखन् स्वप्नं हि पश्य जनः माता भारतवर्ष गौरव विषयं सर्वैः सदा स्वीकृतं लोकानां निजमान रक्षण कृता भाषामृता सुंदरी भाषा भारतवर्ष संस्थितमता ब्राह्मी सुरम्या सदा सर्वः भारतवर्ष भूप्रचलितः यः संस्कृतादागतः भाषाय जननी नमामि सततं भूमान रक्षिकाम् नमो नमः। धन्यवाद। इति आचार्याः सन्ति देवकुमार महाभागाः तैः अपि महद्भिः श्लोकैः अत्र प्रस्तुतं विशिष्टं प्रस्तुतम् इति मन्ये। एवं च अयं कालः श्रावणकालः वर्तते श्रावणिकः मासः तथा च तत्र का आपत्तयः सन्ति इति विचारे मया उच्यते तत्र ऋतुसंस्तवं नामकं मम काव्यं वर्तते तत्रत्यम् एकं श्लोकम् अहं सम्प्रति श्रावयामि एकमेव श्लोकम् श्रावणं समुपलक्ष्य महेन्द्रो वर्षयन्निव शिवस्य निवासे अहं काशीतः अस्मि सम्प्रति यद्यपि नेपालतः तथापि वर्षयन्निव शिवस्य निवासे
संप्लवेन सददाति गृहाणाम् आधिदैविकमधुरगिरीणाम् यन्निमज्जयति किञ्जयतीव प्राणिघातमकरोद् बहुरुष्टः वासहीनमकरोद् भुवनमहिं द्रोयुपेन्द्र वचनादिव वृन्दे। इन्द्रः यथा उपेन्द्र वचनाद् वृन्दावनं तत्र जलमग्नम् अकरोत् तथैव इति अत्र तत्र सादृश्यं प्रस्तूयते एवं च उत्प्रेक्ष्यते उत्प्रेक्षा वर्तते। एवमेव उक्त्वा अत्र उपस्थितान् अस्माकं विवेचकवर्यान् एवं च शल्यचिकित्सा विभागाध्यक्षान् गुरुवरान् अत्र आह्वयामि। तान् प्रति द्वित्रान् शब्दान् प्रस्तुवन्तु एवं च अस्मान् कृतार्थं कुर्वन्तु इति। गुरुजी ध्वनि ऑन कर लीजिए गुरुजी। आई आई आवाज? जी गुरुजी आ गई। संस्कृत दिवसस्य पूर्व संध्यायां समायोजिते अस्मिन् कवि समवाये ये कवयः समागताः तेषां कवीनां हृदयस्था या भावना संस्कृतं प्रति देशं प्रति काव्यं प्रति च मया श्रुता मनसि च महान् प्रमोदः संजातः। भवद्भिः यत् कार्यं क्रियते तस्य न कापि उत्प्रेक्षा न कापि परिभाषा न कोऽपि सीमा। एक शब्दद्वयम् अहमपि प्रस्तौमि। धर्मानाचरति स्वाध्यायं कुरुते त्यजति प्रमादधियं या सत्यं ब्रूते सैवेयं वाणी वेदविदां वाणी सा संस्कृतवाणी। मनुभिर्या गीता व्यासैर्या पीता आपीता। मनुभिर्या गीता व्यासैर्या पीता कविभिर्या नीता देवैर्याधीता सेयं गैर्वाणी देवानां वाणी। व्याकरणं वदनं छन्दः पदकमलं व्याकरणं वदनं छन्दः पदकमलं काव्यं यच्छ्वासः सुहृदयमावासः सा कविता वाणी हंसयुता वाणी। शिवतांडव दिव्या हरिलीला नव्या शिवतांडव दिव्या हरिलीला नव्या सुखद कथा श्रव्या शंकर गुरुवंद्या सा ही धर्मवाणी सा पुराण वाणी। कलित कला कलिता ज्ञान निशा स्फुरिता लोचन शैत्य प्रदा चंद्रालोकयुता अमृता सा वाणी सा संस्कृत वाणी। वेदानुद्धरति दैत्यं दायति पौलस्त्यं जयति म्लेच्छान् मूर्छयति यत्र चक्रपाणि सा संस्कृत वाणी। काव्य प्रकाशानां ध्वन्यालोकानां भाष्य प्रदीपानां अभिनव भावानां या सा सुरवाणी सा संस्कृत वाणी। यः कौमारहरः सोऽयं यत्र वरः यः कौमारहरः सोऽयं यत्र वरः चेतस औत्कण्ठ्यं नापि मना कौण्ठ्यं शीलाया वाणी सा संस्कृत वाणी। वापीं स्नातुमितो यत्र गता दूती
तन्वङ्ग्यार्हृदये नव्यैवाकूति वापीं स्नातुमितो यत्र गता दूती तन्वङ्ग्यार्हृदये नव्यैवाकूति व्यङ्ग्यार्था वाणी सा संस्कृतवाणी। अंतिम या चास्त्य सुमध्या सई सा वै तनुमध्या तनुमध्या छंदसी या चास्त्य सुमध्या सा वै तनुमध्या रमणीया वाणी विबुधानां वाणी जगतां या वाणी सर्वेषां वाणी सा संस्कृतवाणी सा संस्कृतवाणी। धन्यवाद सर्वेषां। धन्यवादः गुरुवर्यान्। एते भवन्ति आचार्यः महान्तः ये तत्र साहित्यदर्पणम् आधृत्य एवं च वेदानुद्धरते जगन्निवहते भूगोलमुद्बिभ्रते इत्यादि श्लोकार्थम् आदाय तत्र हृद्गतं हार्दं सौहार्द्यं च प्रस्तुवन्ति इति मन्ये। धन्यवाद। इतः परम अंततां प्रति गच्छति अयं कार्यक्रमः। अत्र समवेतान् कविधौर्यान् अहं धन्यवादार्हान् धन्यतां विजिज्ञापयिष्यन्नस्मि सम्प्रति। एवं च वैदिकगणमिमं प्रति कार्तज्ञं बिभर्मि। एवं च यत् संस्कृतमयं वातावरणम् अचीकरत्। एवं च समवायम् अहं संस्कृत काव्य कलापालापैः अत्र अस्मान् कृतार्थान् अकुर्वन् अत्रत्याः सर्वेपि ते धन्यवादार्हाः सन्ति इत्युक्त्वा अहम् एवमेव उक्त्वा विशिश्रामयिष्यन्नस्मि। नमो नमः। सर्वेभ्यो नमः। नमो नमः।